ദശകം അൻപത് പാദാദികേശ വർണ്ണനം അവസാന ദശകത്തിൽ ഭഗവാനെ പാദാദികേശം വർണ്ണിച്ച് ഭഗവാനെ സ്തുതിക്കുവാൻ വേണ്ടി രചിച്ച ഗ്രന്ഥത്തിലെ തെറ്റുകൾക്ക് ക്ഷമയാചിച്ചുകൊണ്ട് ശരീരത്തിലും മനസ്സിലും ഭഗവാന്റെ കാരുണ്യപ്രവാഹത്തിനായി പ്രാർത്ഥിച്ചുകൊണ്ട് ഗ്രന്ഥം അവസാനിപ്പിക്കുന്നു ्रुद्धदशेन्द्रियस्य हृदि मे प्रोद्भुल्लपद्मोपमे प्रत्यग्रोद्गतकल्पपल्लवमृदुस्पर्शम् विमर्श क्षणे प्रत्यक्षी भवदाद् भवत्पदयुगम् प्रौढे स्तपोमय धनैतरैर्योगिभिः मणिनूपुरौ हृदि करोम्यङ्घ्री तवोभौ शुभौ सङ्गीतेन भृशं विरं सति मुदा भृङ्गीश्वर शङ्कर सिंहेनेव महावनावटविले पाण्डेभराजं सरः क्रवरेण पातितमहो संक्षेपदशृण्वत जङ्खे ते प्रणमामि यद्बलमभूत्वत्पार्श्वदैरीक्षितम् किं के कानि पदं पदेथ पदानि स्वारस्यादविलम्ब्य दातुमृतं भक्तेभ्य इच्छावशाद् दूरस्थान् महतोल्पमात्तमभितो हस्ताग्रशक्यग्रहौ गोप्तुं विनिहितौ जानामि ते जा। गोप्तव्यद्वितयस्य पात्रयुगलं यद्भक्तियुक्तात्मना ऊरूलेढिपटे तवाटति बहिः काञ्चीगुणे सञ्चरत्यारूढोपर्यानलोभमवशं नाभिह्रदे मज्जति ाराणां तव तारहारसजुषो लक्ष्म्या कटाक्षद्वयम् दूरं यात्यथ लज्जते मय सभाचारीव दुर्योधन केयु ृतं सद्राघिमस्थे मया तानावासितलालितादृतगदाचक्राक्षमालादरान् आराध्याहमवाप्नुवानि चतुरो बाहून् पुमर्थानपि कण्ठे कौस्तुभशालिकम्बुरुचि ण्डलं खण्डेन्दुद्युतिगण्डमुल्स्मितसुधं चन्द्राभमुन्नासिकम् पुण्याहाम्बुकटाक्षवीक्षममिता भ्रूविभ्रमं ते मुखम् वन्दे सुन्दरभालदिप्रतिलकम् किरीटं कचम् एवं तावगरूपधेयमवमृश्यावन्ध्यभावं दधत् लावण्यामृतवीचिभिः स्नपि तधीरावन्द्यते पार्श्वदान् नावा साद्यतवाद्यदास्यमचिराद् सायुज्यमेवाप्नुया प्रत्यक्षे प्रतिबिम्बवद्वद बहिर्मात्रेस्य गात्रस्य मे हृद्यक्षेमपदत्वविभ्रमभृतो वृद्धिक्षया वेक्षिण अध्यक्षो हि भवान् अवैदि विभवं नाहं मया तादृशा यद्यक्षुद्रमुदीरितमुति धिया तत्तक्षमेधास्वयम् शीतं नादिसहे न चोष्णमति च श्रीसङ्गमाधीश्वरा स्वातन्त्र्ये चकितस्तदस्मि सुखितस्त्वत्पार्वतन्त्र्ये स्मृते देहे धातुषु चेन्द्रियेषु शिरसि स्वान्ते तथान्तर्वहि सर्वाङ्गेष्वपि मे तवैव करुणा पियूषधारायता सर्वाङ्गेष्वपि मे तवैव करुणा पियुषधारा